मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। पाठे ईकारांत पुल्लिंग शब्दाः केचन दृष्टाः। तत्र सूत्रद्वयं प्रधानं वर्तते, अचिष्णु धातु प्रवाम योर यंग वांगो इत्येकं सूत्रं। तेन सूत्रेण विवर्णान्तस्य उवर्णान्तस्य च धातोः क्रमेण इयङ् वङौ विधीयते। द्वितीयं सूत्रमस्ति एरनेकाचौ असंयोगपूर्वस्य इति। यदि इवर्णान्तः धातुः संयोगपूर्वः न भवति तर्हि इयण् भवति इति उक्तम्। तस्य अपवादसूत्रम् अचिष्णु धातु इत्यस्य अपवादसूत्रम्। तस्य उदाहरणानि पूर्वस्मिन् पाठे दृष्टानि। अनेकाचः किम् इत्यादि दलकृत्यमपि दर्शितम्। एकं वाक्यम् अत्र एकं वार्तिकं वर्तते, ततः अद्य पठनीयमस्ति। गते कारकेतर पूर्वपदस्य यण न इष्यते। एरनेकाचो संयोगपूर्वस्य इत्यनेन यण् विधीयते। सः यण् कस्य भवति इति अनेन वार्तिकेन उच्यते। गतिकारक इतर पूर्वपदस्य यण् न इष्यते। यण् भवेत् चेत् पूर्वं गतिः भवेत्। गतिसंज्ञा बहूनाम् अस्ति, किन्तु प्रादीनां गतिसंज्ञा अस्ति इति जानन्ति चेत् अलम्। उपसर्गाः क्रियायोगे गतिश्च इति वर्तते सूत्रं। प्रादयः प्रपर अपसम् इत्यादयः एव गतिसंज्ञां प्राप्नुवन्ति। अतः पूर्वं गतिः भवेत्, गतिसंज्ञायुक्तः शब्दः भवेत्। उदाहरणार्थं प्रथी शब्दस्य रूपसिद्धिः अस्माभिः कृता। प्रथी शब्दे प्र इत्यस्ति, थि इत्यस्मात् प्राक् प्र इति वर्तते। प्र इति उपसर्गेषु अन्तर्भवति, अर्थात् अस्य गतिसंज्ञा अस्ति। एवञ्च गतिपूर्वकमेव उदाहरणं दृष्टम्। एवं कारक इत्यस्ति, कारकं पूर्वं भवेत्। तस्य एव गतिः पूर्वमस्ति, कारकं पूर्वमस्ति चेत् एव यण् भवति, अन्यस्य यण् न भवति। उदाहरणार्थं ग्रामणी शब्दस्य रूपसिद्धिः दृष्टा। ग्रामं नयति इति ग्रामणीः। ग्रामं नयति, ग्रामम् इति कर्मकारकं, तस्मात् नी धातुः वर्तते। एवञ्च प्रति इत्यत्र गतिः वर्तते, ग्रामणी इत्यत्र कारकं वर्तते। एतादृशशब्दाः चेत् गतिकारकपूर्वपदं चेत् यण् भवति। इतरस्य गतिकारकेतरपूर्वपदस्य पूर्वपदं गतिकारकेतरं चेत् तत्र यण् न भवति। यण् न भवति चेत् इयं भवेत्। एवञ्च गतिकारकेतरपूर्वपदस्य यण् नेष्यते। तस्य उदाहरणं दर्शयति शुद्धधियौ। शुद्धधीः इत्यत्र शुद्धं ध्यायति इति शुद्धधीः। शुद्धः ब्रह्म, शुद्धं ब्रह्म। शुद्धं ध्यायति इति शुद्धधीः। इति यदि वदामः तर्हि अत्र द्विधा विग्रहवाक्यं दर्शयितुं शक्यते। एकं तु शुद्धं ध्यायति,
द्वितीयं शुद्धा धीहि यस्य सः शुद्धा धीहि यस्य सः अत्र शुद्धाधीः इति यदि विग्रहवाक्यं क्रियते तर्हि शुद्धा इति कारकं न प्रथमाविभक्तौ अस्ति प्रथमाविभक्तिः यदि कर्तृकारकस्य तृतीयाविभक्तिः भवति प्रातिपदिकार्थे प्रथमा इति उच्यते अग्रे ज्ञायते एवञ्च प्रथमाविभक्तिः अस्ति चेत् तदा कारकम् इति न स्वीक्रियते द्वितीयाविभक्तिः अस्ति चेत् कर्मकारकं शुद्धं ध्यायति इति यदि विग्रहवाक्यं प्रदर्श्यते तर्हि शुद्धम् इति कर्मकारकम् एवञ्च कारकपूर्वपदं जातम् शुद्धाधीः यस्य सः इति यदि विग्रहवाक्यं प्रदर्श्यते तर्हि शुद्धा इति कारकं न प्रथमाविभक्तौ अस्ति इत्यतः अतः इदं कारकेतरपूर्वपदं जातम् एवञ्च शुद्धाधीः यस्य सः इति विग्रहवाक्यं चेत् तदा कारकेतरपूर्वपदम् इत्यतः यण् न भवति अस्य यण् न शुद्धाधीः इति विग्रहवाक्यं चेत् शुद्धं ध्यायति इति विग्रहवाक्यं प्रदर्श्यते चेत् तदा तु यण् भवत्येव कारकम् इति कारणेन अस्तु एवञ्च गति कारक इतरपूर्वपदस्य यण्येष्यते शुद्धाधीः यस्य सः इति विग्रहवाक्ये शुद्धधी शब्दः गतिकारकेतरपूर्वपदयुक्तः अतः यण् न भवति शुद्धं ध्यायति इति विग्रहे प्रदर्श्यते शुद्धधी शब्दः कारकं पूर्वपदम् अतः यण् भवति शुद्धध्यौ इति रूपं सिद्ध्यति अस्तु अतः एव अत्र शुद्धधियौ इति दर्शितम् एवञ्च शुद्धाधीः यस्य सः इति विग्रहवाक्यं स्वीकृत्य शुद्धधि शब्दः निष्पादितः अत्र अतः एव शुद्धधियौ अर्थात् अत्र यण् नास्ति किन्तु इयङ् अतिष्ठधातु इत्यनेन इयङ् भवति एवं परमधियौ इत्यत्रापि परमाधीः यस्य सः परमधी परमधीः अत्रापि कारकेतरपूर्वपदं परमाधीः यस्य प्रथमाविभक्तिः वर्तते अतः कारकं न तस्मात् अस्य अपि यण् न भवति अतः परमधियौ इत्येव अस्तु तदा कश्चन प्रश्नः क्रियते कथं तर्हि दुर्धियः वृश्चिकभियः इत्यादि केचन एतादृशप्रयोगाः वर्तन्ते दुर्धियः इति प्रयोगः अस्ति अत्र दुर् उपसर्गपूर्वकधी शब्दः इयङ् वर्तते दुर्धियः इति किन्तु वार्तिकेन किमुक्तं गतिकारक इतरपूर्वपदस्य यण्येष्यते अर्थात् गतिकारकपूर्वपदं चेत् यण् भवेदेव दुर्धियः इत्यत्र दुर् इत्यस्ति उपसर्गः अतः गतित्वं वर्तते एवञ्च दुर्धियः इति यण् खलु भवेत् कथम् इयङादेशः क्रियते अत्र इति प्रश्नः अतः दुर्धियः इति रूपं कथं साधु एवं वृश्चिकभियः इति प्रयोगः वृश्चिकभी शब्दः अत्रापि वृश्चिकात् भीतिः एवञ्च अपादानकारकमस्ति अतः कारकपूर्वपदम् इत्यतः अत्रापि यण् भवेत् अतः वृश्चिकभियः इति प्रयोगः कथं साधु इति अनयोः विषये अनयोः प्रयोगयोः विषये प्रश्नः कथं तर्हि दुर्धियः वृश्चिकभियः
इत्यादि दुर्धियः इत्यत्र गति इति गतिपूर्वपदस्य उदाहरणं वृश्चिकभियः इति कारकपूर्वपदस्य उदाहरणं वृश्चिकात् भीः वृश्चिकभिः तदा उच्यते दुस्थिताधीः एषाम् इति विग्रहे अत्र विग्रहवाक्यं दुस्थिताधीः दुस्थिताधीः एषाम् इति विग्रहः एवञ्च दुर्रित्यस्य धीशब्देन सह सम्बन्धः नास्ति प्रथमतः अत्र धीः इति क्रियावाचकपदं न बुद्धिः इत्यर्थः दुस्थिताधीः इति विग्रहवाक्ये धीः इति बुद्धिः इत्यर्थः एवञ्च क्रियापदं न क्रियावाचकं पदं न चेत् गतिसंज्ञापि न भवति तत्र उपसर्गाः क्रियायोगे गतिश्च इति सूत्रक्रमः गतिसंज्ञाविधायके सूत्रे क्रियायोगे इति पदम् अनुवर्तते अतः क्रियायोगे एव गतिसंज्ञा विधीयते अत्र धीशब्दः बुद्धिवाचकः इत्यतः सः गुणवाचकः शब्दः भवितुमर्हति न तु क्रियावाचकः एवञ्च क्रियावाचकः न इत्यतः दुर्रित्यस्य धीशब्दमाश्रित्य गतिसंज्ञा एव कर्तुं न शक्यते अत्र दुस्थिताधीः इति विग्रहवाक्यं प्रदर्शितम् एवञ्च स्थितशब्दसम्बन्धेन दुर्रित्यस्य गतित्वमस्ति किन्तु धीशब्दसम्बन्धेन दुर्रित्यस्य गतित्वं नास्ति एवञ्च दुरः गतित्वम् अस्ति उत न इति प्रश्ने कृते उभयमपि उत्तरं दुरः गतित्वम् अस्ति नास्ति च कथमस्ति स्थाधातु निरूपित उपसर्ग गतित्वम् अस्ति दुस्थिता स्था इति क्रिया धातुः एवञ्च स्थित इति क्रिया बोध्यते अतः क्रियायोगे दुर्रित्यस्य गतित्वम् अस्ति स्थितशब्दनिरूपितगतित्वम् अस्ति किन्तु धीशब्दनिरूपितगतित्वं दुर्रित्यस्य नास्ति अत्र तु दुर् यद्यपि दुस्थिता इत्यस्ति किन्तु समस्तपदं तु दुर्धी इति भवति धीशब्दनिरूपितगतित्वं नास्ति इत्यतः तदाश्रित्य अत्र यण् भवति इति वक्तुं न शक्यते धीशब्दस्य यण् भवेत् तन्निरूपितगतित्वम् यदि अस्ति तर्हि एव यण् भवति धीशब्दनिरूपितगतित्वं नास्ति अतः अत्र यण् न भवति च इयङः प्रयोगः समीचीनः एव तदेव उक्तं दुस्थिताधीः एषामिति विग्रहे दुर् इत्यस्य धीशब्दं प्रति गतित्वमेव नास्ति धीशब्दनिरूपितगतित्वं दुर् इत्यस्य न वर्तते अतः अत्र यण् न प्रवर्तते तदा पुनः पृच्छते कथञ्चित् गतित्वम् अस्ति खलु दुर् इत्यस्य धीशब्दनिरूपितगतित्वं नास्ति अस्तु किन्तु स्थितशब्दनिरूपितगतित्वं तु अस्ति एव अतः गतित्वम् अस्ति इति कारणेन कुर्मः यण् इति चेत् न यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः यत्क्रियायुक्ताः प्रादयः यत्क्रियासम्बन्धेन सम्बन्धः वर्तते प्रादीनां एवञ्च तादृशक्रियावाचकं प्रत्येव ते गत्युपसर्गसंज्ञकाः अर्थात्
तादृश क्रियावाचकस्य किमपि कार्यं कर्तव्यं गतिसंज्ञा उपसर्गसंज्ञा आश्रित्य तर्हि कर्तुं शक्यते। येन सह यत्क्रियां निरूपित गतित्वं नास्ति तस्य शब्दस्य गतिसंज्ञा आश्रित्य कार्यं कर्तुं न शक्यते। अस्मिन् उदाहरणे स्थितशब्दनिरूपित गतित्वं दुर्रित्यस्य अस्ति अतः स्थितशब्दस्य किमपि कार्यं कर्तव्यं गतित्वं आश्रित्य चेत् कर्तुं शक्यते, किन्तु धीशब्दनिरूपितगतित्वं दुर्रित्यस्य नास्ति अतः तदाश्रित्य अत्र किमपि कार्यं कर्तुं न शक्यते। तस्मात् इदं गतिकारकपूर्वपदं गतिपूर्वपदं इति वक्तुं न शक्यते, अतः यणपि न भवति, यङः प्रयोगः समीचीनः एव। तदेव उक्तं यत् क्रियायुक्ताः प्रादयः तं प्रत्येव तत्क्रियावाचकं प्रत्येव गति उपसर्गसंज्ञकाः संज्ञाः भवन्ति। अस्तु, प्रश्नः अस्ति वा? द्वितीय दुर्धियः इति पदस्य विषये उक्तं, दुर्धियः इति प्रयोगः समीचीनः। किमर्थं समीचीनः? दुर्रित्यस्य गतित्वमेव नास्ति, धीशब्दनिरूपितगतित्वं दुर्रित्यस्य नास्ति अतः गतिपूर्वपदं न इदं, तस्मात् यण् न भवति। द्वितीयम् उदाहरणमस्ति वृश्चिकभियः इति। अयं प्रयोगः कथं समीचीनः? वृश्चिकात् भीः इति खलु वक्तव्यं, तथा उच्यते चेत् अपादानकारकं खलु अस्ति अतः कारकपूर्वपदं जातम्, अतः तस्मात् तत्र यण् भवेदेव इति प्रश्ने उच्यते। अत्र अपादानत्वं न विवक्षितं, कारकाणि विवक्षातः भवन्ति, अपादानत्वं विवक्षितं चेत् अपादानसंज्ञा अस्ति, पञ्चमी विभक्तिः भवति। अत्र अपादानत्वं न विवक्षितं किन्तु सम्बन्धमात्रं विवक्षितम्, अतः वृश्चिकात् भीः इति विग्रहवाक्यं न, किन्तु वृश्चिकस्य भीः इति विग्रहवाक्यं च। षष्ठी समासः, वृश्चिकस्य भीः इत्युक्ते षष्ठी भक्तिश्चेत् अत्र कारकं नास्ति, तस्मात् यदि वृश्चिकस्य भीः इति विग्रहवाक्यं स्वीक्रियते तदा कारकत्वं नास्ति इत्यतः कारकपूर्वपदं न, तस्मात् यण् न भवति किन्तु इयङेव भवति। तदेव उक्तमत्र वृश्चिकशब्दस्य बुद्धिकृतम् अपादानत्वं न इह विवक्षितम्। अपादानत्वम्, अपादानत्वं बुद्धिकृतं, बुद्ध्या विभागः चिन्त्यते, वृक्षात् पर्णं पतति, तत्र पर्णं वृक्षात् पृथक् भवति इति बुद्ध्या चिन्त्यते, बुद्धिकृतम् अपादानत्वं न इह विवक्षितं। तर्हि किं विवक्षितम्? अत्र सम्बन्धमात्रविवक्षा, अतः षष्ठीमाश्रित्य विग्रहवाक्यं प्रदर्शनीयं, तदा तु कारकपूर्वपदं न इत्यतः यणपि न भवति, तस्मात् इयङः प्रयोगः समीचीनः। इति कः अर्थः? वृश्चिकसम्बन्धिनी अथवा अन्यप्रकारेण परिहारः प्रदर्श्यते, वृश्चिकसम्बन्धिनीभिः वृश्चिकभिः इति उत्तरपदलोपो वा। शाकपार्थिवादी इति कश्चन गणः वर्तते, तस्मिन् गणे उत्तरपदलोपः स्वीक्रियते, शाकप्रियः पार्थिवः शाकपार्थिवः, तत्र प्रियशब्दस्य लोपः, शाकप्रियः पार्थिवः शाकपार्थिवः, एवम् उत्तरपदलोपी समासः अयं। तद्वत् अत्रापि वृश्चिकसम्बन्धिनीभिः इति विग्रहवाक्यं, सम्बन्धिनी शब्दस्य लोपः, उत्तरपदं वृश्चिकसम्बन्धिनी
वृत्तपदं नाम वस्तुतः मध्ये मध्ये विद्यमानं पदमिदं तस्य लोपः अतः वृश्चिकसम्बन्धिनीभिः सम्बन्धिनी इत्यस्य लोपः वृश्चिकभिः एवञ्च वृश्चिकशब्दस्य भीशब्देन सह साक्षात् सम्बन्धोऽपि नास्ति अतः कारकपूर्वपदम् इत्यपि वक्तुं न शक्यते। एवञ्च वृश्चिकसम्बन्धिनीभिः वृश्चिकभिः उत्तरपदलोपे कृते अपि यण् न भवति तदा इयगेव भवेत्। अतः दुर्धियः वृश्चिकभियः इत्यादि प्रयोगाः समीचीनाः एव। कथं विग्रहवाक्यं प्रदर्शते इत्याश्रित्य एतादृशप्रयोगाणां साधुत्वं निरूपयितुं शक्यते। प्रश्नास्ति वा एतद्विषये? अग्रिमः शब्दः सुधी शब्दः सुष्ठु ध्यायति अथवा शोभनाधीः यस्य सः अत्र सुधी शब्दस्य विषये कश्चन विशेषः। यद्यपि यण् भवेत् किन्तु अस्य यण् न भवति न भू प्रश्नः कः प्रादष्टम् इदं पदं किम् इति न ज्ञातम्। अत्र सुधी शब्दस्य यण् न भवति किमर्थं न भू सुधियोः एतयोः यण् न स्यात् अचि सुपि अञ्च पूर्वसूत्रापवादः एरनेकाचो संयोगपूर्वस्य इत्यनेन यण् विधीयते तस्य अपवादसूत्रमिदं भू शब्दस्य सुधी शब्दस्य च यण् न भवति अतः यण् न भवति चेत् किं भवेत् इयं भवेत् तस्मात् सुधीः सुधियौ सुधियः इति इयमेव एवं सुधियं सुधियौ सुधियः इत्यादीनि रूपाणि। अस्तु अग्रिमः शब्दः सखायम् इच्छति सखीयति ततः क्विप् सखायम् इच्छति इत्यत्र सखि शब्दात् इच्छति सखायम् इच्छति इत्यर्थे क्यच् प्रत्ययः सुप आत्मनः क्यच् इति कश्चन सनादिप्रत्ययः दशरथः पुत्रम् आत्मनः इच्छति दशरथः पुत्रीयति अयं कश्चन सनादिप्रत्ययः इच्छति आत्मनः इच्छति इत्यर्थे भवति सुबन्तात् अत्रापि सखायम् इच्छति इत्यर्थे सखि शब्दात् क्यच् प्रत्ययः क्यच् प्रत्यये य इति अवशिष्यते ककारस्य चकारस्य च इत्संज्ञा ततः सखि शब्दस्य दीर्घः भवति अतः सखीय इति रूपं सिद्ध्यति। अयं कश्चन धातुः सखीय इति धातुः सनादिप्रत्ययान्ताः सर्वदापि धातवः भवन्ति तस्मात् अयमपि धातुः सखीय इति धातोः क्विप् प्रत्ययः क्विप् प्रत्यये वकारः अवशिष्यते अन्येषाम् इत्संज्ञा अस्ति किन्तु वस्तुतः शिवकारस्यापि लोपः भवत्येव अत्र सखीय इत्यत्रापि
उभयोः वर्णयोः अकारस्य यकारस्य च लोपः भवति, अन्त्यस्य अकारस्य लोपः भवति एवं यकारस्यापि लोपः अतो लोपः इति सूत्रमस्ति तेन अकारस्य लोपः लोपः व्योः वलि इति सूत्रं वर्तते तेन यकारस्य लोपः एवञ्च सखी व इत्यवशिष्यते वकारस्यापि वेः अपृक्तस्य इति सूत्रमस्ति अपृक्तस्य वकारस्य लोपः इति सूत्रं सूत्रस्य अर्थः तेन सूत्रेण वकारस्यापि लोपः भवति अतः सखी इति अवशिष्यते तस्य एतादृश सखी शब्दस्य प्रक्रियाम् इदानीं प्रदर्शयन्ति अस्तु ईकारान्तः पुल्लिङ्गः सखी शब्दः किन्तु अत्र प्रक्रिया सखी शब्दः कथं निष्पादितः इति चेत् सखायम् आत्मनः इच्छति इत्यर्थे क्यचि तस्मात् क्विपि कृते क्वि प्रत्यये सर्वे वर्णः लुप्यन्ते सखीय इति धातुः तत्र यु उभयोः अपि लोपः सखी शब्दः सिद्ध्यति एवञ्च यः सखायम् इच्छति सः सखी अयमीकारान्तः पुल्लिङ्गशब्दः अस्य प्रक्रियाम् अग्रे प्रदर्शयन्ति मध्ये कश्चन विचारः अत्र अकारस्य लोपः कृतः सखीय अकारः आसीत् अन्ते तस्य अकारस्य लोपः कृतः इदानीं कश्चन प्रश्नः क्रियते स्थानिवद्भावः इति विषयः पूर्वं पाठितः अस्ति अयम् अकारलोपः प्रत्ययम् आश्रित्य भवति प्रत्यये परे अकारस्य लोपः वकारस्य लोपः केन सूत्रेण वेरपृक्तस्य वेः अपृक्तस्य अपृक्तम् इति काचित् संज्ञा एकः एव वर्णः वर्तते चेत् सः अपृक्तसंज्ञां प्राप्नोति अपृक्त एकाल् प्रत्ययः इति अपृक्तसंज्ञाविधायकं सूत्रम् एकः एव अल् सः च प्रत्ययः चेत् अपृक्तसंज्ञा अपृक्तस्य वेः लोपः इति वेरपृक्तस् इति सूत्रस्य अर्थः तेन सूत्रेण लोपः अस्तु तम् अत्र क्विप्रत्ययम् आश्रित्य अकारस्य लोपः कृतः एवञ्च अयम् अकारलोपः परनिमित्तः परः प्रत्ययः तं निमित्तीकृत्य लोपः भवति अतः परनिमित्तः लोपः परनिमित्तः अजादेशः अकारस्य लोपः अतः अजादेशः परनिमित्तः अजादेशः स्थानिवत् स्यात् स्थानिभूतादचः पूर्वत्वेन दृष्टस्य कार्ये कर्तव्ये इदम् अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावविधायकसूत्रस्य अर्थः परनिमित्तः अजादेशः अकारस्य लोपः परनिमित्तः प्रत्ययं निमित्तीकृत्य लोपः भवति सः लोपः स्थानिवत् स्यात् एवञ्च लोपः कृतः चेदपि अकारः अस्ति इत्यर्थः स्थानिभूतादचः पूर्वत्वेन स्थानीभूतात् अकारात् पूर्वं विद्यमानः वर्णः कः अत्र ईकारः अस्ति यकारोऽपि अस्ति सः अपि लुप्तः ईकारः वर्तते पूर्वत्वेन दृष्टस्य ईकारस्य कार्ये कर्तव्ये किं कार्यं कर्तुं शक्यते यण् कर्तुं शक्यते ईकारादकारे परे यण् सन्धिः भवितुमर्हति अतः स्थानिवद्भावेन ईकारस्य यण् भवतु इति प्रश्नः अकारलोपस्य स्थानिवत्त्वम् आश्रित्य ईकारस्य यणि प्राप्ते उच्यते क्वौ लुप्तं न स्थानिवत् इदं वार्तिकं क्वौ अर्थात् क्विप् प्रत्ययः क्वौ इति क्वि इत्यस्य सप्तमे विभक्तिः क्वौ परे क्विपि परे यत् लुप्तं क्विप् प्रत्यये परे यस्य लोपः कृतः तस्य स्थानिवद्भावः न भवति क्विप् प्रत्यये परे कस्य लोपः कृतः यकारस्य अकारस्य च लोपः कृतः तयोः स्थानिवद्भावः नास्ति अत्र तु अकारस्य क्विप् प्रत्यये परे अकारस्य लोपः कृतः अतः अकारस्य स्थानिवद्भावः न भवति
स्थानीवद्भावः न भवति न भवति चेत् यणपि न भवति अतः सखी इत्येव प्रातिपदिकं सिद्धं तस्मात् सुबुत्पत्तिः प्रदर्श्यते अस्तु अत्र पंक्तिः अल्लोपस्य स्थानीवत्वात् यणि प्रान्ते कौलुप्तं न स्थानीवत् अतः यण् न भवति अस्तु अग्रे इदानीं सखी शब्दः ईकारान्तः पुल्लिङ्गः सखी शब्दात् सु इति स्थिते सखी सु इदानीं तत्र यदा अस्माभिः सखी शब्दस्य ह्रस्वान्त सखी शब्दस्य प्रक्रिया कृता तदा सखा सखायौ सखायः इति रूपाणि साधितानि अर्थात् तत्र अनङादेशः कृतः अनङ्सौ इति सूत्रेण सखी शब्दस्य अनङ् भवति सौ परे इति इदानीम् अत्र प्रश्नः अत्र तु सखी शब्दः वर्तते एवञ्च अस्य अनङ् भवति उत न सखी शब्दस्य भवति अयं तु सखी शब्दः अतः अनङ् कर्तुं शक्यते उत न इति प्रश्ने उच्यते पूर्वम् एका परिभाषा पाठिता एकदेशविकृतम् अनन्यवत् अयं सखी शब्दः अपि सखी शब्दादेव साधिता अस्ति सखी शब्दात् यच् प्रत्ययं कृत्वा अयं शब्दः निष्पादितः एवञ्च अयम् एकदेशविकारः वर्तते सखी इति नास्ति सखी इति वर्तते किन्तु मूलशब्दः स एव इति कारणात् एकदेशविकृतम् अनन्यवत् एकदेशविकारः वर्तते चेदपि अयम् अन्यः इति न परिगणनीयम् अन्यः इति न भावनीयम् एवञ्च अयम् अन्यः न इति स्वीक्रियते चेत् अस्यापि अनङ् भवितुम् अर्हति अतः अस्यापि अनङ्गीकृते सखन् इति भवति पुनः पूर्ववदेव तथा सखिशब्दस्य यथा प्रक्रिया कृता तद्वदेव अत्रापि प्रक्रिया कर्तव्या भवति सखन्नसु सु इत्यस्य लोपः अतः नकारान्तः इति कारणात् दीर्घः भवति सर्वनामस्थाने च असम्बुद्धौ सखान् नकारस्य लोपः सखा पूर्वं यथा प्रक्रिया कृता तद्वदेव तत्र पश्यन्ति चेत् ज्ञायते सखा सखायौ सखायः इत्येव इत्यपि अयं सखी शब्दः किन्तु प्रक्रिया समाना सखा सखायौ सखायः सखायं सखायौ इत्येव अस्तु तदेव अत्र उक्तम् एकदेशविकृतस्य अनन्यतया अनङ् णित्वे णित्वं कुत्र अन्यत्र द्विवचने बहुवचने च णित्वं कृतम् अतः एव वृद्धिः भवति सखी इत्यस्ति णित्वम् अस्ति चेत् वृद्धिः अतः सखौ एचोयवायावः सखायौ इति रूपं साधितं पूर्वं तद्वदेव अत्रापि प्रक्रिया कर्तव्या अस्तु एवञ्च सखा सखायौ सखायः सखायं सखायौ अत्र सम्बुद्धौ हे सखीः इत्येव विशेष सखी शब्दः इत्यतः हे सखीः असम्बुद्धौ सौ एव अनङ् इत्युक्तम् अतः अत्र अनङ् न भवति अग्रे अमि सखी अमि पूर्वरूपात् परत्वात् यणि प्राप्ते अत्र सखी शब्दः इत्यतः अयं वस्तुतः धातुः किमर्थं सनाद्यन्ताः धातवः भवन्ति इत्युक्तं धातुः इति कारणेन अत्र यण् प्राप्तं प्रथमं तु अमिपूर्वः इति पूर्वरूपं प्राप्तं पूर्वरूपं बाधित्वा एरनेकाचो इत्यनेन यण् प्राप्तं यणमपि बाधित्वा वृद्धिरेव भवति अमि पूर्वरूपात् परत्वात् यणि प्राप्ते ततोपि परत्वात् सख्युरसम्बुद्धौ इति प्रवर्तते अतः अत्रापि
वृद्धि एव भवति अतः सखायम् इत्येव सखायम् सखायम् एवञ्च सखि शब्दस्य प्रक्रिया यथा कृता तद्वदेव अत्रापि कर्तव्या सखायम् सखायम् शशि अत्र तु वृद्धिः सर्वनामस्थानप्रत्यये परे एव एवञ्च द्वितीयविभक्तेः बहुवचने वृद्धिः नास्ति तदा यण् भवति अतः सख्यः तु सखा सखायौ सखायः सखायं सखायौ सख्यः अग्रे सख्या सखीभ्यां सखीभिः इत्यादि अस्तु द्वितीयम् अग्रिमः शब्दः सः खेन वर्तते इति सखः पुनः सखी शब्दः एव किन्तु प्रकारान्तरेण व्युत्पत्तिं प्रदर्शयन्ति सः खेन खम् आकाशः आकाशेन सह वर्तते इत्यर्थे सः खेन वर्तते पुत्रेण सह वर्तते सपुत्रः एवं खेन सह वर्तते इति सखः तम् इच्छति इति सखीः तम् इच्छति नाम पुनः अत्र सुपात्मनः क्यच इत्यनेन क्यच् प्रत्ययः कृतः अस्ति सख तस्मात् क्यच् क्यच् प्रत्ययः क्रियते चेत् ईकारः भवति सख इत्यस्य यथा दशरथः पुत्रीयति पुत्रशब्दः पुत्रीय इति रूपं भवति एवं सखशब्दः चेदपि तत्र क्यच् प्रत्यये परे ईकारादेशः भवति अतः सखीय इत्येव धातुः तस्मात् क्विप् प्रत्यये कृते पुनः अकारस्य यकारस्य च लोपः भवति क्विप् प्रत्यये अपि सर्वे वर्णाः लुप्यन्ते पुनः सखी इत्येव शब्दः अस्तु एवं सुखम् इच्छति सर्वेषां मिलित्वा प्रक्रियां प्रदर्शयन्ति सुखम् इच्छति इति सुखीः सुखशब्दः वर्तते तम् आत्मनः इच्छति इत्यर्थे पुनः क्यच् सुखीय इति धातुः तस्मात् प्रत्यये कृते सुखी इति रूपम् एवं सुतम् आत्मनः इच्छति इत्यर्थे सुतीय इति धातुः तस्मात् क्विपि कृते सुती इति प्रातिपदिकम् तस्य प्रथमविभक्तौ एकवचने सखीः सुखीः सुतीः इति रूपाणि अस्य तु यणेव भवति अयं सखी शब्दः अन्यः सः केन वर्तते इत्यर्थे सख शब्दात् निष्पादितः शब्दः अयं न तु सखा सखायौ इति त्रयः सखि शब्दः तेन निष्पादितो न अतः अत्र अनङ् णित्वद्भावः एते न प्रवर्तेते तस्मात् यणेव भवति धातुः इति कारणात् एरनेकाचो इत्यनेन यणि सखीः सख्यौ सख्यः सख्यं सख्यौ सख्यः सख्या सखीभ्यां सखीभिः इत्यादीनि रूपाणि केवलं पञ्चम्यां षष्ठ्यां च एकवचने तत्र ख्यत्यात् परस्य इति सूत्रं पठितं सख्यशब्दस्य प्रक्रियाकारे सख्युः इति रूपं साधितं तत्र वृत्तौ खीतिशब्दाभ्याम् इति दीर्घयोः अपि ग्रहणम् आसीत् खीति इति वर्तते चेदपि यण् भवति इति तत्र वृत्तौ उक्तम् अत्र तु खी सखी इति तत्र खी इति वर्तते एवं सुखी खी इति अस्ति सुती शब्दे ति इति वर्तते अतः एतेषां सर्वेषां पञ्चम्यां षष्ठ्यां च यण् भवति ख्यत्यात् परस्य ख्यत्यात् परस्य तेन यण् न उकारः यणि कृते उकारः उकारः विधीयते खीतिशब्दाभ्यां खीतिशब्दाभ्यां कृतयणादेशाभ्यां यणि कृते ख्यत्यात् परस्य तेन उकारः विधीयते अतः अत्रापि कथं प्रक्रिया सखी पञ्चमी चेत् अस् यणि कृते सख्यस् इदानीम् अकारस्य उकारे सख्युस् सख्युः एवमेव सुत्युः इत्यत्रापि अस्तु सख्युः सुख्युः सुखी शब्दः सुतिशब्दः सुत्युः
विशेष कोपि नास्ति सर्वत्र उकारः भवति दीर्घ पाठस्य इदं प्रयोजनम् इति दर्शितम् ख्यत्यादिति दीर्घस्यापि ग्रहणात् उकारः अस्तु यदि प्रश्नः अस्ति इदानीं हस्तमपि उद्धर्तुं शक्नुवन्ति अन्म्यूट् कृत्वापि वक्तुम् अवकाशं दातुं शक्नोमि यतः इदानीं तु सङ्ख्यापि न्यूना जाता बहवः तु न सन्ति अतः यदि साक्षात् प्रष्टुम् इच्छन्ति तर्हि अपि अन्ते प्रष्टुं शक्नुवन्ति अस्तु उट्टङ्क्या एव उट्टङ्क्या पृच्छन्ति चेत् सुलभम् अन्यथा साक्षात् यदि प्रष्टुम् इच्छन्ति तर्हि अन्ते प्रष्टुं शक्नुवन्ति हस्त उद्धरणार्थम् अवकाशः भवति हस्तम् उद्धृत्य उद्धरन् चेत् अहम् अवकाशं ददामि अस्तु अग्रे अग्रिमः शब्दः लूनी शब्दः लूनम् इच्छति इति लूनीः लून इत्यत्र लूञ् धातोः कृतप्रत्ययः किन्तु तकारस्य नकारः भवति अतः लून इति रूपं सिद्ध्यति लूनम् इच्छति इत्यर्थे पुनः क्यच् प्रत्ययः तस्मात् क्विप् तत्र क्विपः सर्वे वर्णः लुप्यन्ते लूनीय इति धातुः यकारस्य अकारस्य च लोपः लूनी इति रूपं भवति लूनीः इति प्रथमः भक्तौ एकवचने एवं क्षामम् इच्छति इति क्षामीः क्षाम इत्यपि क्षै धातोः कृतप्रत्ययान्तं रूपं किन्तु अत्र कृतप्रत्ययस्य मकारादेशः भवति तकारस्य अतः क्षाम इति रूपं भवति क्षामम् इच्छति इति क्षामीः एवं प्रस्थीमम् इच्छति इति प्रस्थीमीः अत्रापि प्र उपसर्गपूर्वक स्त्यै धातुः तस्मात् कृतप्रत्ययः तकारस्य मकारादेशकृते प्रस्थीम इति रूपम् तम् इच्छति इत्यर्थे प्रस्थीमीः एवञ्च एतेषां प्रक्रिया लूनी क्षामी प्रस्थीमी किमर्थम् एते शब्दाः आनीताः इति ज्ञायते एतेषाम् आरम्भे कोऽपि विशेषः नास्ति लूनीः लून्यौ लून्यः एवं क्षामीः क्षाम्यौ क्षाम्यः सर्वत्र यणयो भवति ङसिङसोः पञ्चम्यां षष्ट्याञ्च यणि कृते एकम् उदाहरणं स्वीकरोमि लूनी शब्दं स्वीकरोमि लूनी अस लूनी अस किं भवति लून्यस् इति भवति यणि कृते इदानीं लून्यस् इति कृते अत्र ख्यत्यापरस्य इति सूत्रे खीति शब्दाभ्यां खीति शब्दाभ्याम् इति उक्तं तस्य एव उकारः भवति इति अत्र तु लूनी शब्दः एवञ्च नकारः वर्तते खकारोऽपि नास्ति तकारोऽपि नास्ति अतः अत्र यण् भवति उत न इति प्रश्ने अतः यण् भवति कथम् अत्र यण् भवति इति चेत् मया उक्तं लूनी शब्दः लू धातोः क्तप्रत्यये कृते तकारस्य नकारादेशकृते लून इति रूपं सिद्ध्यति वस्तुतः अयं लूत शब्दः तकारः आसीत् तकारस्य नकारः भवति किन्तु तकारस्य नकारविधायकं सूत्रं त्रिपाद्यां वर्तते अतः असिद्धम् असिद्धत्वात् ख्यत्यात्परस्य इति सूत्रं तु सपादसप्ताध्याय्याम् अस्ति तस्मात् अस्य सूत्रस्य दृष्ट्या ख्यत्यात् परस्य इति सूत्रदृष्ट्या अत्र नकारः नास्ति किन्तु तकारः एव वर्तते असिद्धत्वात् तस्मात् तकारः अस्ति इति कारणेन ख्यत्यात् परस्य इति सूत्रं प्रवर्तते लून्युः इति रूपं सिद्ध्यति एवं क्षामीः इत्यत्रापि क्षात इति कृतप्रत्यये कृते क्षात इति भवेत् किन्तु तकारस्य मकारादेशः भवति क्षाम इति रूपं सिद्ध्यति अत्रापि मकारादेशविधायकं सूत्रं त्रिपाद्यां वर्तते असिद्धं तस्मात् तकारः अस्ति
मकरस्य इति सूत्रं प्रवर्तते एवं प्रस्थीम शब्देपि एवमेव सर्वत्रापि असिद्धत्वात् आदेशस्य असिद्धत्वात् तकारान्तः ती शब्दान्तः इति मत्वा क्षत्यात् परस्य इति सूत्रं प्रवर्तते तस्मात् उकारः भवति लून्युः क्षाम्युः प्रस्थीम्युः इति रूपाणि अन्यानि सर्वा अन्यत्र विशेषः नास्ति एतेषु पञ्चम्यां षष्ठ्यां च विशेषः लूनी इत्युक्ते लूनी लून लुइ छेदने इति धातुः इदानीं पठितं लिखितं कृतम् इति प्रयोगः क्रियते कृ धातोः उक्ता प्रत्यस्ते कृतं पठधातोः पठितम् एवं लो धातोः उक्ता प्रत्ययश्चेत् लूत इति भवेत् भवेत् तथा न भवति लून लुइ छेदने इत्यस्ति यथा छिन्नम् इत्यर्थे लून इति प्रयोगः लूनवान् सः सः सस्यं लूनवान् छेदने अर्थे तम् इच्छति इति अर्थे अत्र लूनि इति शब्दः निष्पायतः एवं क्षाम इत्यत्र अपि क्षै क्षये इति धातुरस्ति क्षाम इति पदं प्रसिद्धम् इति भाति नाम अन्यासु क्षाम तत्र क्षयः जातः चेत् तदा क्षाम क्षात इति भवेत् तत्प्रत्ययान्तं रूपं किन्तु तकारस्य मकारे क्षाम इति रूपं भवति तदेव क्षयः क्षयितम् इत्यर्थः वक्तुं शक्यते क्षाम इत्यस्य अस्तु इति सर्वे तत्प्रत्ययान्तः एव शब्दः अतः धातोः यः अर्थः स एव अर्थः स्त्री शब्दसङ्घातयोः इत्यस्ति शब्दे स्त्री इति धातुः वर्तते अतः एवं तत्र पचधातोः अपि पक्व इति रूपं भवति पक्त इति न भवति पचधातोः प्रत्यये पक्त इति भवेत् किन्तु तकारस्य वकारादेशः भवति अतः पक्व सः ओदनं पक्ववान् पक्तवान् इति रूपं न भवति किमर्थम् एते सर्वे अपि आदेशः तप्रत्ययस्य आदेशः वर्तन्ते तेन पक्वं सः पक्ववान् इति प्रयोगः अस्तु अतः धातोः अर्थः एव तस्मात् तप्रत्ययः अग्रे शुष्कीयतेः क्विप् अत्र शुष्क शुषधातुः कृतप्रत्ययः एव किन्तु ककारादेशः भवति अतः शुष्क इति रूपं सिद्ध्यति किञ्च शुष्क इत्यस्मात् शुष्कम् आत्मनः इच्छति इत्यर्थे तस्मात् क्यच् प्रत्यये कृते अत्र पुनः क्विप् प्रत्ययस्य लोपः यकारस्य अकारस्य च लोपः शुष्की इति रूपं शुष्कीः इति इदमपि दत्तम् अत्रैव पक्वीः किञ्च पचधातोः क्तप्रत्ययः पक्त इति भवेत् किन्तु तत्रापि वकारादेशः भवति अतः पक्व इति रूपं तं पक्वम् आत्मनः इच्छति इत्यर्थे पक्वी इति इकारान्तः शब्दः अत्र संयोगः अस्ति उभयत्रापि शुष्कि एवं पक्वी इति संयोगः वर्तते यदि संयोगः वर्तते धात्ववयवसंयोगपूर्वः चेत् तदा यण् न भवति इति उक्तं तस्मात् इयङेव भवति अतः शुष्कीः शुष्कियौ शुष्कियः एवं पक्वीः पक्वियौ पक्वियः इत्यादीनि रूपाणि नसिंहसोः अपि शुष्कियः इत्येव इति अनयोः शब्दयोः विशेषः सर्वत्र इयङ् भवति इति विशेषः यण् न भवति अस्तु किञ्च एते सर्वेपि शब्दाः तप्रत्ययान्ताः सर्वेषामपि आदेशः वर्तते अतः द्रष्टुं तप्रत्ययान्तरूपमेव न दृश्यते अस्तु इतः आरभ्य लून इत्यतः आरभ्य लून क्षाम प्रस्थीम शुष्क पक्व पञ्च अपि तप्रत्ययान्ताः शब्दः तस्मात् क्यच् प्रत्ययः कृतः इति इकारान्त पुल्लिङ्गशब्दाः समाप्ताः
प्रश्न अस्ति वा? अग्रे उकारान्त पुल्लिङ्गशब्दाः प्रसिद्धः शब्दः उकारान्त पुल्लिङ्गः शम्भुशब्दः किन्तु प्रक्रियायां कोऽपि विशेषः नास्ति शम्भुशब्दस्य घिसंज्ञा वर्तते हरिशब्दस्य अपि घिसंज्ञा आसीत् अतः हरिशब्दस्य प्रक्रियाकाले यानि यानि सूत्राणि प्रवृत्तानि सर्वाण्यपि सूत्राणि शम्भुशब्दस्य प्रक्रियाकाले अपि प्रवर्तन्ते च प्रक्रियायां कोऽपि भेदः नास्ति अतः शम्भुरु हरिवत् इति उक्तं च किमपि नूतनं सूत्रं नास्ति एवं विष्णु वायु भानु आदयः एते सर्वेपि उकारान्ताः हरिशब्दवदेव रूपाणि प्राप्नुवन्ति अतः वक्तव्यं नास्ति तस्मात् अग्रिमः शब्दः उकारान्तः पुल्लिङ्गः क्रोष्टु शब्दः शृगालः इत्यर्थः क्रोष्टु इत्यस्य एवञ्च क्रोष्टु शब्दस्य अत्र सूत्रमस्ति त्रिज्वत् क्रोष्टुः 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 त्रिजन्तेन तुल्यं वर्तते असंबुद्धौ सर्वनामस्थाने परे क्रोष्टु शब्दः उकारान्तः सः असंबुद्धौ सर्वनामस्थाने परे इति सर्वनामस्थानप्रत्यये परे त्रिजन्तेन तुल्यं रूपं प्राप्नोति त्रिच् प्रत्ययान्त शब्देन अर्थात् क्रोष्टृ इति ऋकारान्तशब्देन तुल्यं रूपं प्राप्नोति इत्यर्थः तस्मात् अग्रे उक्तं क्रोष्टुशब्दस्य स्थाने क्रोष्टृशब्दः प्रयोक्तव्यः इत्यर्थः अतः उकारान्तः पुल्लिङ्गः क्रोष्टुशब्दः इति उच्यते चेदपि सर्वनामस्थानप्रक्रियाकाले क्रोष्टृशब्दमाश्रित्य एव प्रक्रिया कर्तव्या क्रोष्टृशब्दस्यैव प्रक्रिया यतः क्रोष्टुशब्दः त्रिजन्तेन तुल्यं वर्तते सर्वनामस्थाने परे अतः क्रोष्टृशब्दः इति स्वीकृत्य एव प्रक्रिया कर्तव्या एवञ्च क्रोष्टृसु इति स्थिते अस्तु क्रोष्टृसु इति स्थिते अग्रे सूत्राणि इदानीं ऋकारान्तः शब्दः जातः अतः ऋकारान्तशब्दानां विषये यानि सूत्राणि वर्तन्ते तानि सूत्राणि अत्र प्रवर्तन्ते ऋकारान्तशब्दसम्बद्धसूत्राणि इदानीं निरूपयन्ति ऋतो ङि सर्वनामस्थानयोः इति अग्रिमं सूत्रं ङि अर्थात् सप्तम्येकवचनप्रत्ययः ङौ सर्वनामस्थाने च पदे ऋदन्तस्य अङ्गस्य गुणः ऋकारान्तस्य अङ्गस्य गुणः भवति इति सामान्यं सूत्रं तस्य अपवादसूत्रम् अग्रिममस्ति रुदुषनस्फुरुदंसोनेहसाञ्च रुदन्तानाम् उषनसादीनां तत्र त्रयः सन्ति उषनस् पुरुदंस् अनेहस् एते सर्वेपि हलन्तशब्दाः एतेषां हलन्तशब्दप्रक्रियाकाले प्रक्रियां प्रदर्शयन्ति ऋत् इत्यस्ति ऋकारान्ताः इत्यर्थः तेषां विषये केवलम् अत्र निरूप्यते रदन्तानाम् उषनसादीनाञ्च अनं स्यात् असम्बुद्धौ सौपरे च असम्बुद्धौ सौ अनम् अन्येषु सर्वनामस्थानप्रत्ययेषु परेषु गुणः इति आभ्यां सूत्राभ्यां ज्ञायते अतः अत्र सुप्रत्यये परे असम्बुद्धि सुप्रत्ययः अयं तस्मात् असम्बुद्धौ सौ अनङ्गीकृते क्रोष्टन् इति रूपं सिद्ध्यति अन्त्यस्य स्थाने अन्त्यस्य ऋकारस्य स्थाने भवति अतः क्रोष्टन् स इदानीं दीर्घः भवेत् दीर्घविधायकं सूत्रम् अग्रिमं वर्तते अप्त्रन्त्रस्वस्त्र नप्त्र नेष्ट्र त्वष्ट्र क्षत्र होत्र पोत्र प्रशास्त्रूणाम् इति दीर्घविधायकं सूत्रम् अर्थः अबादीनाम् अप् आदीनाम् अप् इति जलम् इत्यर्थे विद्यमानः शब्दः तस्य प्रथमाभक्तौ एक बहुवचने आपः इति रूपं भवति अनेन सूत्रेण एव दीर्घः स तु हलन्तस्त्रीलिङ्गशब्दः अतः तत्र तस्य प्रक्रियां प्रदर्शयन्ति तं शब्दं विहाय अन्ये सर्वेपि ऋकारान्ताः
अपादीनाम अप इत्यादीनाम उपधायाः दीर्घः स्यात् असंबुद्धौ सर्वनामस्थाने परे संबुद्धिवर्जित सर्वनामस्थान प्रत्यये परे उपधायाः दीर्घः अयम् क्रोह अत्र तृन् तृच् इत्यस्ति अन्येषां विषये अनन्तरं वदामि अप तृन् तृच् इति वर्तते तृन् इत्यनेन तृन् प्रत्ययान्ताः शब्दाः लभ्यन्ते तृन् इत्येव पाणिनेः सूत्रं वर्तते एवं तृच् इत्यनेन तृच् प्रत्ययान्ताः शब्दाः गृह्यन्ते अयं क्रोष्टुशब्दः तृच् प्रत्ययान्तः कथं ज्ञातं तृज्वत् क्रोष्टुः इति पूर्वं सूत्रं पठितम् अस्माभिः तृजन्तवत् तृजन्तेन तुल्यम् इति उक्तमस्ति अतः अयं तृच् प्रत्ययान्तः एवञ्च तृच् प्रत्ययान्तस्य अस्य उपधायाः दीर्घः भवति असम्बुद्धौ सर्वनामस्थाने परे अतः अस्य दीर्घे कृते क्रोष्टान् इति जातम् क्रोष्टान् स अग्रे सकारस्य हल्ङ्याभ्यो दीर्घासुतिस्य प्रकृतं हल इत्यनेन लोपः नकारस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन लोपः अतः क्रोष्टा इति प्रथमाविभक्तौ एकवचने रूपं सिद्धम् अस्तु अपादीनाम् उपधायाः दीर्घस्य असंयुक्तौ सर्वनामस्थाने परे अत्र कश्चन एते अन्ये शब्दाः सन्ति खलु स्वस्त्र नप्त्र नेष्ट्र त्वष्ट्र इत्यादयः एते शब्दाः किमर्थम् उक्ताः एते सर्वेपि तृन्तृच् प्रत्ययान्ताः एव खलु इति चेत् तदा उच्यते एते उणादिभ्यशब्दाः स्वस्त्र नप्त्र इत्यादयः गुणादयः अर्थात् अव्युत्पन्नाः एवञ्च तृन्तृच् प्रत्ययान्ताः शब्दाः न एते ये उणादिशब्दाः ते अव्युत्पन्नाः इति स्वीक्रियन्ते अतः तृन्तृच् प्रत्ययान्ताः न तृन्तृच् प्रत्ययान्ताः न इत्यतः एतेषां शब्दानां ग्रहणं न प्राप्तम् तृन्तृच् इत्यनेन स्वस्र नप्त्र नेष्ट्र इत्यादीनाम् उपधायाः दीर्घः न प्राप्तः अतः अव्युत्पन्न ऋकारान्तशब्दानाम् अपि दीर्घविधानार्थं पृथक्तया पार्थक्येन स्वस्रादीनां ग्रहणम् इति एकम् उत्तरम् अस्तु अव्युत्पन्नाः एते शब्दाः अतः तृन्तृच् इति पदाभ्याम् अनयोः एतेषां शब्दानां ग्रहणं न भवति तस्मात् एतेषामपि उपधायाः दीर्घविधानार्थं पृथक् निर्देशः अस्तु यदि व्युत्पन्नाः इति स्वीक्रियते इदम् अव्युत्पत्तिपक्षे उक्तं व्युत्पत्तिपक्षोऽपि वर्तते एते सर्वेपि व्युत्पन्नाः शब्दाः उणादिसूत्रेण एतेषां व्युत्पत्तिः प्रदर्श्यते अतः एतेपि व्युत्पन्नाः अर्थात् एतेपि तृन्तृच् प्रत्ययान्ताः एव शब्दाः इति स्वीक्रियते चेत् तदा एतान् विहाय अन्येपि शब्दाः औणादिकाः वर्तन्ते ऋकारान्ताः एवञ्च यदि औणादिकानां ग्रहणम् औणादिकानां तृन्तृच् प्रत्ययान्तानां ग्रहणं तर्हि एतेषामेव इति नियमार्थं स्वस्रादीनां ग्रहणम् अतः नप्त्रादि इति स्वीकृतं नप्त्रादिग्रहणं व्युत्पत्तिपक्षे नियमार्थं पक्षद्वयम् उणादयः अव्युत्पन्नाः इति एकः पक्षः उणादयः व्युत्पन्नाः इति एकः पक्षः उणादयः अव्युत्पन्नाः इति पक्षे ते तृन्तृच् प्रत्ययान्ताः एव न अतः तेषां ग्रहणार्थं सूत्रम् अपेक्षितं सूत्रे एतेषाम् उल्लेखः अपेक्षितः उणादयः व्युत्पन्नाः इति पक्षे एतेपि तृन्तृच् प्रत्ययान्ताः एव भवन्ति यतः उणादिषु अपि प्रत्ययः विधीयन्ते एव अतः एतेपि तृन्तृच् प्रत्ययान्ताश्चेत् तदा एतेषां ग्रहणं किमर्थम् इति चेत् नियमार्थम् उणादिसिद्धानां तृन्तृच् प्रत्ययान्तानां ग्रहणं चेत् एतेषामेव अन्येषां ग्रहणं न भवति औणादिकानाम् इति नियमार्थं
व्युत्पत्ति पक्षे एतेषां उल्लेखः तदेव उक्तं नप्त्रादि ग्रहणं व्युत्पत्ति पक्षे नियमार्थम् उनादि निष्पन्नानां त्रिजन्तानां चेत् भवति तर्हि नप्त्रादीनामेव इति नियमशरीरं कः नियमः उनादि निष्पन्नानां त्रिजन्तानां भवति चेत् तर्हि अस्मिन् सूत्रे वर्तन्ते नप्त्रादयः तेषामेव अन्येषां नास्ति इति नियमार्थम् एतेषाम् उल्लेखः तेन किं प्रयोजनम् इति चेत् पितृ भ्रातृ प्रभृतीनां न पितृशब्दः अपि औणादिकः पाणिनेः प्रक्रियया अयं न सिद्ध्यति यदि व्युत्पन्नः इति स्वीक्रियते तर्हि पितृशब्दस्य पितृशब्दः अपि तृन्तृच् प्रत्ययान्तः एव भवति किन्तु नियमः कृतः इति कारणेन एतेषां उणादिनिष्पन्नानां दीर्घश्चेत् एतेषामेव इति नियमनेन पितृशब्दः उणादिनिष्पन्नः चेदपि एतेषु पितृशब्दः न वर्तते इत्यतः तस्य दीर्घः न भवति अतः पिता पितरौ पितरः दीर्घः नास्ति कर्ता कर्तारौ कर्तारः दीर्घः वर्तते सः तृच् प्रत्ययान्तः पितृशब्दस्य दीर्घः नास्ति पिता पितरौ पितरः एवं भ्राता भ्रातरौ भ्रातरः दीर्घः न भवति किमर्थं न भवति एतेष अस्मिन् सूत्रे एतेषां शब्दानां ग्रहणं नास्ति तर्हि उद्गातशब्दस्य कथं दीर्घः उद्गातशब्दः अपि उणादिनिष्पन्नः एव खलु स च अस्मिन् सूत्रे न पठितः इति चेत् उद्गातशब्दस्य तु भवत्येव कथं ज्ञातं समर्थानां प्रथमाद्वादि सूत्रे भाष्ये उद्गातारः इति प्रयोगः भाष्यकारेण कृतः एवञ्च भाष्यकारेण दीर्घः प्रयुक्तः इत्यतः उणादिनिष्पन्नः चेदपि उद्गातशब्दस्य दीर्घः भवत्येव अतः उद्गाता उद्गातारौ इति रूपं सिद्ध्यति इत्येवं क्रोष्ठशब्दस्यापि तृच् प्रत्ययान्तत्वात् दीर्घे कृते क्रोष्ठा इति रूपं सिद्धम् अस्तु अग्रे क्रोष्टारौ क्रोष्टारः अग्रिमे पाठे पश्यामः परित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।